निर्वाणदशकम्। न भूमिर्न तोयं न तेजो न वायुर्न खं नेन्द्रियं वा न तेषां समूहः अनैकान्तिकत्वात् सुषुप्त्यैकसिद्धः तदेको वसिष्ठः शिवः केवलोऽहम्। न वर्णा न वर्णाश्रमाचारधर्मा न मे धारणाध्यानयोगादयोऽपि अनात्माश्रयोऽहं ममाध्यासहानात् तदेको वसिष्ठः शिवः केवलोऽहम्। न माता पिता वा न देवा न लोका न वेदा न यज्ञा न तीर्थं ब्रुवन्ति सुषुप्ता निरस्ताति शून्यात्मकत्वात् तदेको वसिष्ठः शिवः केवलोऽहम्। न साङ्ख्यं न शैवं न तत्पाञ्चरात्रं न जैनं न मीमांसकादेर्मतं वा विशिष्टानुभूत्या विशुद्धात्मकत्वात् तदेको वसिष्ठः शिवः केवलोऽहम्। न शुक्लं न कृष्णं न रक्तं न पीतं न पीनं न कुञ्जं न ह्रस्वं न दीर्घम् अरूपं तथा ज्योतिराकारकत्वात् तदेको वसिष्ठः शिवः केवलोऽहम्। न जाग्रन्न मे स्वप्न को वा सुषुप्तिर्न विश्वो न वा तैजसः प्राज्ञको वा अविद्यात्मकत्वान्त्रयाणां तुरीयं तदेको वसिष्ठः शिवः केवलोऽहम्। न शास्ता न शास्त्रं न शिष्यो न शिक्षा न च त्वं न चाहं न चायं प्रपञ्चः स्वरूपावबोधाद्विकल्पा सहिष्णुः तदेको वसिष्ठः शिवः केवलोऽहम्। न चोर्ध्वे न चाधो न चान्तर्न बाह्यं न मध्यं न तिर्यं न पूर्वापरादिक् वियद्व्यापकत्वादखण्डैकरूपः तदेको वसिष्ठः शिवः केवलोऽहम्। अपि व्यापकत्वादितत्वात् प्रयोगात् स्वतः सिद्धभावादनन्याश्रयत्वात् जगत्तुच्छमेतत् समस्तं तदन्यस्तदेको वसिष्ठः शिवः केवलोऽहम्। न चैकं तदन्यद्वितीयं कुतः स्यान्न चाकेवलत्वं न वा केवलत्वं न शून्यं न चाशून्यमद्वैतकत्वात् कथं सर्ववेदान्तसिद्धं ब्रवीमि। इति श्रीमच्छङ्कराचार्य विरचितं निर्वाणदशकस्तोत्रम्।